चेत एकेनैव अलम्। हरे नमः। इको असवर्णे शाकल्यस्य ह्रस्वश्च इति वर्तते। हरे नमः। नत्वा सरस्वतीं देवीं सुधां पुण्यां करोम्यहं पनिनीय प्रवेशाय लाङ्कुशिधां कौमुदीम् अयोन रोरक एवं I ouch हैवरत लं यमगननं हबहन धर्मदस जबगददस कपचत कपचतो कपैसे प्रसारकौ हे तमाला आगच्छतु। इति सदा तमाला давай इति महेश्वराणि इति माहेश्वराणि सूत्राणि अनादि संज्ञार्थानि। прочитай. Вот садись, вот тебе подсказка тут. कुत्र गतः? अधः गतः. विलीनः। समीचीनम्। इदानीम् अन्यत् वर्तते तत्र वार्तिकं सिति च इति वार्तिकं वर्तते। अन्यत् वार्तिकं तत्र उपलभ्यते वा? लघुसिद्धान्तकौमुदी मध्ये नास्ति। अन्ना उपलभ्यते वा? इदानीम् अष्टाध्यायी सैट् मध्ये पश्यामि न तत्र मास्तु, तत्र सर्वम् उपलभ्यते। अष्टाध्यायी मध्ये उपलभ्यते, परन्तु अत्र प्रासंगिकत्वेन अत्र न लिखितं। कुत्र? लघुसिद्धान्तकौमुदी मध्ये एवं किल? अस्ति। अत्र इको असवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्मिन् सूत्रे न समासे इति एतदुक्तम्। अनन्तरं पुनः सिति च इति अन्यद्वार्तिकं वर्तते। सिति च नाम इत्यस्य अर्थः कः? यत्र सकारः इत् भवति, सकारः इत् यस्य सः सित्, सकारः इत् यस्य सः सित् भवति। एवञ्च सिति, सिति नाम यत्र सकारः इत् वर्तते तत्र पुनः किं भवति? सिति परे उक्तकार्यं न भवति। किम् उक्तं कार्यं? ह्रस्वः। अत्र किं कार्यम् उक्तम्? इको असवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्मिन् सूत्रे असवर्णे अचि परे इकः प्रकृतिभावः कथितः। एवं किल? न प्रकृतिभावः कथितः एकं कार्यम्, अनन्तरं ह्रस्वश्च इति द्वितीयं कार्यम् उक्तम्। इदानीं यत्र सकार इत् प्रत्ययः परे भवति तत्र पुनः उक्तकार्यं न भवति, अर्थात् ह्रस्वः न भवति, अनन्तरं प्रकृतिभावश्च न भवति। अतः किं भवति? इदानीं पार्श्वम् इति वर्तते। पार्श्वम् इति रूपं सिद्ध्यति। यद्यपि अत्र किं भवति? पर्शु इति वर्तते। पर्शु इत्यस्य उपरि नस् प्रत्ययः आगच्छति। नस्। पर्श्वा नस् वक्तव्यः इति अन्यद्वार्तिकं वर्तते। पर्श्वा नस् वक्तव्यः इति अन्यद्वार्तिकं वर्तते। एवञ्च पर्शु शब्दस्य उपरि नस् आगतं। नस् इत्यत्र नकारः इत् सकारोपि इत् अकारः आगच्छति केवलं। पर्शु प्लस् अ इति भवति। नकारः इत् किल, अतः किं भवति? आदिवृद्धिः भवति। अचोन्यिनिति इति तत्र तद्धितप्रकरणे सूत्रं वर्तते, अत्र न भवति। अचोनिनिति इति सूत्रं वर्तते, तद्धितेष्वचामादेः इति सूत्रं वर्तते। एवञ्च तत्र आदिवृद्धिः उच्यते। निति निति च प्रत्यये परे आदिवृद्धिः भवति इति उक्तम्। एवञ्च किं भवति? पार्श्वम् इति रूपं सिद्ध्यति। पर्शु अ
परशु अ इत्यत्र यद्यपि अनेन सूत्रेण आ इति परे वर्तते अतः अत्र किं प्रकृतिभावः आवश्यकः आसीत् परन्तु प्रकृतिभावः न आगच्छति कुतः परशु इत्यत्र इक् वर्तते इक् मध्ये उकारः अन्तर्भूतः परशु इति अतः उकारस्य पुनः अचिपरे इति उक्तम् असवर्णे अचि इति अकारः वर्तते एवञ्च असवर्णे असवर्णः अच् अपि परे वर्तते एवञ्च किं भवेत् प्रकृतिभावः भवेत् परशु अ इत्येव तिष्ठेत् परन्तु तथा रूपं न भवति किन्तु किं भवति नकारः अत्र इत् भवति अतः अचोनिनिति इति सूत्रेण तद्धितेष्वचामादेः इत्यादि तत्र सूत्रमुक्तम् आदिवृद्धिः भवति पार्श्वम् इति भवति यणपि भवति परशु प्लस् अ पर्श्व पार्श्व नपुंसकत्वात् पार्श्वम् इति भवति ज्ञातं वा भोः किं चिन्तयति वद किं अत्र किं वक्तव्यं यत् न ज्ञायते तद् वक्तव्यम् ओके आलोचना लहरिः कुत्र वर्तते तद् वक्तव्यम् अत्र कथम् इति प्रष्टव्यम् अतः इदानीम् अत्र किं न भवति प्रकृतिभावः न भवति यण् भवति पार्श्वम् इति रूपं सिद्ध्यति कुतः इति चेत् सिति च इति वार्तिकं वर्तते सकार इत् अत्र भवति कुतः नस् इत्यत्र सकारः इत् भवति प्रत्यये एवञ्च सकार इत् प्रत्ययः यदा परे भवति तदानीम् इको असवर्णे अचि शाकल्यस्य ह्रस्वश्च इको असवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रेण प्रकृतिभावः न आगच्छति पार्श्वम् इति रूपं सिद्धम् ओके Перевод, пожалуйста. किं भोः किं वदति पद्मावती न ज्ञातं वा Анувадам. नैव नैव अन्ना एवं करोतु पुनः संस्कृतेनैव वक्तव्यम् अन्ना महोदयेय यतः तदर्थ इदानीं किं सम्पन्नम् इति अन्ना अहं वदामि अनन्तरं भवती रष्यन् भाषायां वदति तत् श्रुत्वा अर्थज्ञानं जायते इति दृष्ट्या पद्मावती मया यदुक्तं तत् न श्रुतम् तत्तेव समीचीनं वर्तते सरलया वाण्या सरलया भाषया मुदरया गिरा अहं वदामि किल मुदरया गिरा वल्गुवाक्यया हृदि मनोज्ञया पुष्करे क्षणे इति एवम् उक्तं किल सरलया वाण्या उक्तं संस्कृतभाषायाम् अतः इदानीं किं करणीयम् आरम्भे एव अर्थज्ञानार्थं प्रयत्नः करणीयः अन्यथा किं भवति पद्मावती इदानीं कुमुदाक्षः वदति कुमुदाक्ष वद अत्र किं सम्पन्नम् इति वदतु I don't understand. No. आचार्य मम प्रश्नः अत्र अस्ति वदतु तत्र चक्री योगः तत्र चक्री अत्र पदान्ते इ परन्तु पार्श्व नास् पदान्ते न तत् प्रत्यय समानमेव पर्शु इति वर्तते पर्शु पदान्तः एव पदान्तः एवं पदान्तो भवति परन्तु नास् प्रत्ययः अनन्तरं नास् प्रत्ययः अनन्तरम् आगच्छति नस् प्रत्ययः
एतद् न किं सु औजस् अमौक्षस् अत्र यः प्रत्ययः उक्तः सः सुप्रत्ययेषु मध्ये नस् प्रत्ययः न अन्तर्भूतः ज्ञातं वा सुप्रत्यये मध्ये नस् इति वर्तते नस् इति न भवति नस् तत् सुप्रत्ययः न अन्यः प्रत्ययः पदान्तस्य उपरि आगच्छति इदानीं सः प्रत्ययः अस्तु नकारस्य लोपः तदनन्तरम् आकारः आगच्छति उयोगः आ तत्र प्रकृतिभावः न भवति एतेन सूत्रेण किमर्थमिति वार्तिका अस्ति सित् प्रत्यय किं वार्तिका सित् नित्यसमासयोः शकालप्रतिषेधः वक्तव्यः सकार इति यत्र भवति प्रत्यये तादृशप्रत्यये परे सति पूर्वस्थितस्य अत्र प्रकृतिभावः न आगच्छति अतः पर्षु शब्दः वर्तते स एव पदान्तः एव अतः वार्तिके किं वर्तते पर्श्वा नस् वक्तव्यः इति वर्तते ज्ञातं वा पर्षु पर्षुनि पर्षूनि इति शब्दः पर्श्वा पर्षुभ्यां पर्षुभिः इति पदान्तः एव तत् अन्यत् पृच्छतु वदतु शीघ्रं समयः गच्छति इति अन्यथा पद्मावती एकघण्टा अभूत् इति वदति अनन्तरं शीघ्रं वदतु अहं किञ्चित् रसविषयं वदामि वदतु В общем, вот этот сутра, который мы в прошлый раз изучали, она говорит о том правиле, что если ик варнаха в конце слова есть, то по правилу предыдущего учителя, если есть асаварна буква следующая, например, чакри, атра, и последняя, а первая, они асаварна, поэтому здесь, в принципе, может быть, если при этом они встречаются, то длинная может стать короткой, опционально. Чакри, йогаха атра может стать чакри атра или может стать сандхи чакриартра. Но есть запрещающая вартика, которую Ачарья сейчас сказал, которая касается сит пратяя, у которой заканчивается на букву с, например, вот это нас пратяя. Эти пратяи, когда присоединяются к концу слова, вот здесь я ссылку на нее как раз скинула, на вот этот, прям на эту сутру с этой вартикой. Здесь говорится, просто я не поняла, почему паршу плюс нас, там же не должна была быть длинная у, она так и встает, паршу плюс нас, не и се уходят, остается и поэтому не вначале показывает на усиление гласной, поэтому это понятно, там будет паршва. Здесь она стала в сандхи, все правильно. Но разве там было не метам для вот этого предыдущего правила? Вот это я не уловила, если кто-то понял. Ну, то есть здесь то, что не будет опций. Здесь всегда будет паршва. По идее, опция должна быть, чтобы вартику надо было, не шедха вартику надо было сказать для вот этого суффикса. Тогда должна была быть опция для нее, а я не вижу тут опции. Потому что у долго нету, да? Ика саварне, у это ик, все хорошо, а саварне, там дальше а стоит, шакалесиас харасваха ча. Разве она должна была стать длинной? Нет, не должна. Почему? Раз просто. Да. Ачарья, татра паршу йогаха нас, паршу укараха дирга на. Насти. Татра дирга укарася нимиттам насти. Храсва эва. Асту.
То есть там, видимо, для дирги нету никакой опции, просто это говорится, что... Просто говорится, что не будет вот это применяться, то, что здесь же опция есть, либо она будет храсва, либо будет, как она? Соединиться. Икояначи. В икояначи соединиться. То есть здесь храсва, она не останется. Этот сутрам икояначи апавадава? इदानीम् आगच्छति किल अपवादसूत्र एव विकल्पत्वात् आगच्छति Викальпатвена, апавада-рупена, агантум. Асту. Я смотрела, когда другую лекцию, вот это, учительница, она сказала, это очень-очень редкая сутра, так очень практически неприменимо. Идем дальше. एतत् शाकल्यस्य मते इति उक्तम् Мгм. अतः शाकल्यस्य मते एवं भवति अन्यथा किं भवति यण् भवति पार्श्वम् इति रूपं सिद्ध्यति Самаяках ваям и ян санди крумаха. यण् सन्धि एवम् अत्रापि यण् सन्धिरेव अनन्तरं किं वर्तते भवतां पुस्तके अचोरहाभ्यां द्वे एतद् वर्तते किल सर्वत्रापि नास्ति तदेव येषाम् इच्छा वर्तते ते स्वीकुर्वन्ति येषाम् इच्छा नास्ति ते तत्पुस्तके त्यजन्ति तत् इदानीं पश्यतु अचोरहाभ्यां द्वे इति अन्यद् वर्तते अचः रहाभ्यां द्वे अर्थात् अचः इत्यस्य अर्थः कः अचः पराभ्यां रेफहकाराभ्यां रहाभ्यां नाम किं रेफ तथा हकार रेफहकाराभ्यां परस्य यरः द्वे वास्तः यर्वर्णाः यानि ये यर्वर्णाः ये सन्ति तेषां यर्वर्णानां द्वित्वम् आगच्छति द्वे वास्तः द्वित्वं विकल्परूपेण आगच्छति अतः किं भवति यर्वर्णो नाम कः यर्नाम किं पद्मावती यर् Нашруяте подмал. Я вспоминаю яр. Хаяварата. yes Lang. correct Ayavaratu Lang. yar Яр. Сарвевьян джанани. kapayushasa sar yar यर्वर्णानां कृते Сарвевья द्वित्वम् джанани आगच्छति। хакарася вина. Вина. अतः इदानीं गौरी प्लस औ इति स्थिते किं भवति गौर्यौ इति भवति तत्र एकः यकारः एक्स्ट्रा आगतम् अस्ति केन सूत्रेण अनेनैव सूत्रेण यरः द्वे अस्माभिः न लिख्यते किल गौर्यौ इत्यत्र अस्माभिः किं लिख्यते एकः एव यकारः लिख्यते कुतः एकः यकारः लिख्यते अन्ना Викальпена эшаха сутраха. विकल्पः अतः एकः यकारः लेखितुं शक्यते अथवा यकारद्वयम् अपि लेखितुं शक्यते गौरी गौर्यौ इति अत्र लिखितं न समासे इति समाससन्दर्भे नास्ति अतः वाप्यश्वः एतत् पुनः अस्माभिः पूर्वमेव उक्तम् एवं किल अनन्तरं ऋत्यकः इति अन्यत् सूत्रं वर्तते 1 मिनिट् हरि ओम् हाय್ ಹೇಳು ಕೃಷ್ಣ ಓ ದೇವರು ಒಳ್ಳೇದು ಮಾಡಲಿ ಕೃಷ್ಣ ದೇವರು ರಾಮ ದೇವರು ಹಯಗ್ರೀವ ದೇವರು ಹನುಮಂತ ದೇವರು ವೇದವ್ಯಾಸ ದೇವರು ಎಲ್ಲರೂ ಒಳ್ಳೇದು ಮಾಡಲಿ ಸರಿಯಾ ಸಮೀಚೀನಂ ಕರೋತು ಇರಲಿ ಬಿಟ್ಟ ಎಲ್ಲ ಒಂದ್ಸರಿ ಯೋಚನೆ ಮಾಡಿಕೊಂಡು ದೇವ್ರ ಯೋಚನೆ ಮಾಡ್ಕೊ ಗಣಪತಿ ಯೋಚನೆ ಮಾಡು ಗೊತ್ತಾಯ್ತಾ ಸರಿ ಹೋಗ್ಬಿಡುತ್ತೆ ಎಲ್ಲ ಸರಿ ಬೆಸ್ಟ್ ಆಫ್ ಲಕ್ ಓಕೆ ಬಾಯ್ ಬಾಯ್ ಓಕೆ ಅನ್ನ ಆಮೇಲೆ ಫೋನ್ ಮಾಡು ಬಾಯ್ एग्जाम गमनात् पूर्वं
मत्पुत्री मां पृच्छति इदानीं 5 निमेषेषु एग्जाम् प्रति गच्छामि अतः देवस्य प्रार्थनां करोतु इति अतः मया उक्तं हयग्रीवदेवरु रामदेवः हयग्रीवदेवः हनुमन्तदेवः गणपतिदेवः सर्वे देवाः प्रसन्नाः सन्ति ते अनुग्रहं कुर्वन्ति गच्छतु इति अहं वदामि आम् इदानीं धैर्यम् आगतम् इति कृत्वा सः गच्छति निमेषद्वयं वर्तते गन्तुं तत्पूर्वं करोति एकवारं सर्वस्यापि विस्मरणं न भवेत् स्मरणं भवेत् इति दृष्ट्या ऋत्यकः इति सूत्रं ऋत्यकः नैव अन्यद् अभूत् किल ऋत्यकः ऋतिपरे पदान्ताः अकः प्राग्वद्वा इति उक्तम् ऋतिपरे ऋति इत्यस्य अर्थः कः ऋकारः ह्रस्वऋकारः इत्यर्थः तपरग्रहणः यत्र क्रियते तत्र ह्रस्व ऋकारः इति स्वीकरणीयः इति वर्तते ज्ञातं वा त्रिविक्रमदास अति इति उक्तं कुत्रचित् अति इत्यस्य अर्थः कः अकारे परे परन्तु अति इति कथनात् ह्रस्व अकारे परे इति यथा अर्थः भवति तद्वदेव ऋतिपरे इत्यस्य ह्रस्व ऋकारः यत्र भवति तत्र पदान्तस्य अकः किं भवति प्रकृतिभावः भवति ह्रस्वः अपि भवति प्राग्वत् परन्तु अत्र अपि विकल्पेन तत्सर्वं भवति नित्यसूत्रं न इदं सूत्रं विकल्प विधायकं सूत्रं विकल्पेन कार्याणि अत्र भवन्ति इति उच्यते एवञ्च ब्रह्मर्षिः इति रूपं सिद्ध्यति कथं वर्तते यद्यपि ऋत्यकः इत्यत्र सूत्रे किं वर्तते ऋति प्लस अकः इति द्विपदात्मकम् इदं सूत्रं ब्रह्मा ऋषिः इति वर्तते ब्रह्म शब्दः यद्यपि ब्रह्म इत्यत्र अन्ना एतद् ज्ञातं वा एतद् वदामि शृणोति एकवारं पदद्वयं वर्तते ब्रह्मा इति पदं ब्रह्म इति पदम् उभयमपि पदं पदान्तः एव कुतः अस्माभिः ब्रह्मा इति पुल्लिङ्गशब्दप्रयोगः यदा क्रियते तदानीं चतुर्मुख ब्रह्मा इत्यर्थः ब्रह्म इति यदा शब्दप्रयोगः क्रियते तदानीं भगवान् हरिः इत्यर्थः विष्णुः इत्यर्थः अथातो ब्रह्म जिज्ञासा इत्यस्मिन् सूत्रे ब्रह्म शब्दः प्रयुक्तः न ब्रह्मा ज्ञातं वा अतः ब्रह्मणः जिज्ञासा कर्तव्या ब्रह्मणः इत्यस्य परन्तु रूपं तथैव भवति ब्रह्मा ब्रह्माणो ब्रह्माणः हे ब्रह्मन् हे ब्रह्माणो हे ब्रह्माणः ब्रह्माणं ब्रह्माणो ब्रह्मणः ब्रह्मणा अनन्तरं समानं भवति इदं पुनः ब्रह्म ब्रह्मणे ब्रह्माणि हे ब्रह्म ब्रह्मणे ब्रह्माणि ब्रह्मणा ब्रह्मभ्यां ब्रह्मवे पुनः तथैव रूपं सिद्ध्यति तृतीयादारभ्य अतः अथातो ब्रह्मजिज्ञासा इत्यत्र विद्यमानशब्दः नपुंसकलिङ्गशब्दः परन्तु तस्य शब्दस्यापि चतुर्मुखब्रह्म इति अर्थोऽपि वर्तते न वर्तते इति न बृहजयाति जीवकमलासन शब्दराशिषु इति वर्तते बृह इति धातुः बृहधातुना निष्पन्नः अयं शब्दः ब्रह्म शब्दः एवञ्च बृहधातोः अर्थः कः बृह जाति जीव कमलासन शब्दराशिषु इति वर्तते किम् अण्णा ज्ञातं वा वदतु Когда мы говорим Брахма, то у нас есть две опции. Брахма с длинной А – это Чатурмуха Брахма, и Брахма с короткой А – это Вишну или Хари.
И когда у нас идет сутра Джанмадис, Адхато Брахма Джагняса, там говорится именно про Вишну, про Хари. Там короткое А, и это напумсакам лингам. А когда мы говорим Брахма, он склоняется по типу Атма, и это пумлингам. Но склонение их похоже, начиная с третьего падежа, и поэтому иногда может возникнуть путаница, но мы должны знать, что в принципе корень один и тот же, брих, который увеличивает. अनन्तरं बृहदातोः अर्थाः Брих, который увеличивает. Ким вадами? Брамхаяте, идти брахма. नैव बृहत् ब्रह्म ज्ञातं वा बृहत् ब्रह्म बृहत् बृह धातुः धातोः अर्थः कः इदानीं क्रिण्यकरणे इति धातुः करोति तद्वदेव बृहदात्वर्थः कः बृह जाति जीव कमलासन शब्दराशिषु तद्वदतु Джати, बृहत् рождение, जाति जीव жизнь, कमलासन маласана, лотосное сидение, शब्दराशिषु звук и созвездие или масса. Раши means mass. yes Mass. Moscow Это вот это корень значит. त्रिविक्रमः श्रुतं वा श्रुतं तदानीम् इदानीम् अर्थं वदतु किं शब्दराशिषु इत्यस्य अर्थः कः शब्दानां समूहः करेक्ट् एवं चेत् अर्थः कः यत्र शब्दानां समूहः वर्तते तत्र ब्रह्म इति उच्यते वा न स्पष्टम् इदानीं तद् वक्तव्यं तत् श्रोतव्यं प्रष्टव्यम् अन्ना नैव पृच्छति अन्ना यः यः संशयः अणुसंशयः अल्पसंशयः आगच्छति तद् प्रष्टव्यं पूर्णरूपेण मनसः समाधानं भवेत् तद् वदामि बृहु इत्यस्य धातोः बृहु जाति इति वर्तते किं जाति इत्यस्य ब्रह्म नैव बृहदातुना ब्रह्म इति शब्दः निष्पद्यते ब्रह्म नैव ब्रह्म इति शब्दस्य कति अर्थाः सन्ति इति अत्र उच्यते ब्रह्म इति शब्दस्य ब्राह्मणजातिः इति अर्थः वर्तते ज्ञातं वा Это род, как род. इदानीम् अहं ब्रह्मजातीयः अहम् अर्थात् ब्रह्मजातीयः नाम ब्राह्मणः इति जातिवाचकः ब्रह्मशब्दः अनन्तरम् अहं ब्रह्म इति कः ब्रह्मशब्दस्य जीवः इति अर्थोऽपि वर्तते अनन्तरं बृहज्जाति जीव कमलासनः कमलासनः कः कमलम् आसनं यस्य सः कमलासनः यस्य आसनं कमलं भवति सः कमलासनः भवति कः चतुर्मुख ब्रह्मा ज्ञातं वा अतः नपुंसकलिङ्गब्रह्मशब्दस्यापि तत्र बृहदातोः कमलासनः इति अर्थः वर्तते अतः ब्रह्मा इत्यस्य कमलासनः इत्यर्थः उक्तः अस्माभिः बृहजाति जीव कमलासन शब्दराशिषु इत्यस्य अर्थः कः शब्दराशिषु इत्यस्य अर्थः वेदः किं त्रिविक्रमः वेदः अतः ब्रह्मविद् ब्रह्मैव भवति इति वर्तते ब्रह्मवित् इत्यस्य वेदज्ञानी इत्यर्थः यतः भागवते प्रथमस्कन्धे भागवते तत्र प्रथमा अध्याये शुकाचार्यः वदति किं वदति इदं भागवतं नाम पुराणं ब्रह्मसंहितम् अधीतवान् द्वापरादौ पितृद्वैपायनादहम् इति वदति तत्र इदं भागवतं नाम पुराणम् इदं भागवतं पुराणं ब्रह्मसंहितं वेदसदृशम् अन्ना ज्ञातं वा
ब्रह्म सम्मितं नाम इत्यस्य अर्थः कः वेदसदृशं वर्तते अधीतवान् द्वापरादौ पितृद्वैपायनादहं मम पितुः द्वैपायनात् अहं द्वापरयुगस्य आदिभागे एव अहम् अध्ययनं कृतवान् आदिभागो नाम कृष्णावतारापेक्षया आदिभागे एव अहम् अध्ययनं पितुस्सकाशादेव अहं कृतवान् इति वदति तत्र ब्रह्मसंहितम् इत्यस्य अर्थः कः तद्वदेव अन्यत्र अन्यत्र अयं शब्दः उपयुक्तः भवतां ज्ञातं सः श्लोकः तद्वदामि पुनः सः कः श्लोकः व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः विष्णुसहस्रनाम स्तोत्रस्य आरम्भे अयं श्लोकः आगच्छति व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये इति वर्तते ब्रह्मनिधिः कः वेदव्यासः अत्र ब्रह्मशब्दार्थः कः वेदः वेदनिधिः वेदव्यासः यतः वेदं विभक्तवान् वर्तते अयं व्यासः अतः सः वेदनिधिः ब्रह्मनिधये वेदनिधये वासिष्ठाय नमो नमः वसिष्ठगोत्रोत्पन्नाय श्री वेदव्यासाय नमो नमः इति उक्तम् अतः इदानीं मया हरये नमः इति उच्यते इदानीं ब्रह्मा प्लस ऋषिः इति यदि भवति तर्हि अनेन सूत्रेण यदि ऋषिः इत्यत्र ऋकारः वर्तते ह्रस्वऋकारः वर्तते एवञ्च ऋति परे इति उक्तं ह्रस्वऋकारः वर्तते अयं ब्रह्मा इति शब्दः पदान्तो वर्तते अत्र अक् अपि वर्तते अक् नाम अ इ उ ऋ इति वर्तते अतः अत्र ब्रह्मा इत्यत्र अकारः वर्तते एवञ्च प्रकृतिभावः यदि आगच्छति तर्हि ब्रह्म ऋषिः इति भवति कथं भवति ह्रस्वः भवति ब्रह्मा इत्यत्र आकारः गच्छति ब्रह्म भवति अनन्तरं प्रकृतिभावस्य आगमने ब्रह्म ऋषिः इत्येव तिष्ठति यदि विकल्पः शाकल्यस्य मते एवं संभवति सुरेशाचार्यस्य मते एवं न संभवति किं कुर्मः अतः ब्रह्मर्षिः इति भवति ज्ञातं वा पदान्ताः इति किम् आर्च्छत् इति वर्तते पदान्ताः इति किं कुतः उक्तम् अत्र पदान्तस्य आर्च्छत् इत्यत्र पुनः तदेव उच्यते आर्च्छत् इति वर्तते अत्र आगच्छत् इति तस्य अर्थः वर्तते आ प्लस ऋच्छत् इति भवति अत्र किं भवति एतद् नास्ति पदान्तत्वं नास्ति अतः किं भवति आर्च्छत् इति आर् आगच्छति आरुच्छति इत्यत्र ऋच्छति इत्यत्र ऋत् ऋकारः परे वर्तते ह्रस्व ऋकारः परे वर्तते आ इत्यस्य पुनः किं नास्ति आ इत्यस्य एतद् नास्ति किं नास्ति पदान्तत्वं नास्ति अतः न आगच्छति इति उच्यते एतदेव सुलभं तत्र कोऽपि विशेषः नास्ति Я правильно понимаю, что здесь опциональное правило для, когда после А идет ры или нет? Нет, после А. Аюн, рылрык, после всех вот этих вот гласных. Да, После идет ры. Тогда может Паданта тут предыдущая... случай описан именно, что Да, тогда было если она была долгая, она может стать краткой. Либо будет гунасандхи. Вот. Но это только на конце слова. ऋच्छति इति वर्तते आडजादीनाम् इति सूत्रम्
आट् आगमनं भवति आट् आगमनं भवति चेत् किं भवति आ रुच्यति इति आगतं टित्वात् अचोन्त्यादि टि टित्वात् आगमः आद्यवयवत्वेन आगच्छति अतः आरुच्यति इति वर्तते आकारोपि अक् मध्ये अन्तर्भूतः रुच्यति इत्यत्र ऋकार ह्रस्वऋकारः वर्तते एवञ्च यदि प्रकृतिभावः आगच्छति ह्रस्वः आगच्छति तर्हि अरुच्यति इति भवेत् परन्तु रुच्यति तथा न भवति किं भवति तत्र आटश्च इति सूत्रं वर्तते आटश्च इति सूत्रेण यदि वृद्धिः आगच्छति आर्च्छत् इति रूपं सिद्ध्यति तदेव उक्तम् अत्र प्रश्नं करोतु अन्यथा अनुवादं करोतु पद्मावती उक्तवती समीचीनं समीचीनम् उक्तवती वा इदानीं ज्ञायते तस्यापि झटिति वदति तथैव समीचीनम् अनन्तरम् इदानीम् अच्सन्धिः समाप्ता इदानीं इदानीं हल् सन्धिः इति उच्यते हल् सन्धि मध्ये उपलब्धं वा सूत्रं स्तोश्चुनाश्चुः सकारतवर्गयोः शकारतवर्गाभ्यां योगे शकारतवर्गौ स्तः ज्ञातं वा सकारतवर्गयोः शकारतवर्गाभ्यां योगे शकारतवर्गौ स्तः रामश्येते ज्ञातं वा कथम् अस्ति इति अहं वदामि रामः प्लस शेते इति वर्तते रामः प्लस शेते इति वर्तते अत्र रामः इत्यत्र विसर्गः वर्तते विसर्गस्य विसर्जनीयस्य सः इति सूत्रं भवति केवल अनेन किं भवति रामस् शेते इति भवति इदानीम् अत्र रामस् इत्यत्र सकारः वर्तते सकारतवर्गयोः सकारस्य एवं तवर्गस्य च यदा शकारः तथा चवर्गः परे भवति तदानीं शकारः चवर्गः एव आगच्छति इति उच्यते तावदेव उदाहरणं पश्यामः अर्थज्ञानं ज्ञायते रामः शेते इति वर्तते रामः शेते इत्यत्र रामः इति विसर्गः वर्तते विसर्गस्य विसर्जनीयस्य सः इति सूत्रं तेन सूत्रेण विसर्गस्य सकारः आगच्छति रामसु शेते इति वर्तते रामसु इत्यत्र सकारः वर्तते तस्य परतः शकारः वर्तते यदा सकारस्य शकारः परे भवति तर्हि सकारस्यापि शकारः आगच्छति इति अनेन सूत्रेण उच्यते अतः रामश्येते इति रूपं सिद्ध्यति अनन्तरं रामः प्लस चिनोति रामः चिनोति इत्यत्र पुनः रामः इत्यत्र विसर्गः वर्तते विसर्जनीयस्य सः इति सूत्रेण सकारः आगच्छति रामस् चिनोति इदानीं रामसु इत्यत्र सकारः वर्तते तस्य सकारस्य परे पुनः शकारः नास्ति किन्तु चिनोति इति चवर्गः वर्तते अतः किं भवति सकारस्य शकारः आगच्छति रामश्चिनोति इति रूपं सिद्ध्यति सकारस्य शकारे परे अथवा चवर्गे परे सकारस्य पुनः शकारः एव आगच्छति तत् ज्ञातव्यम् अतः रामः शेते इत्यत्रापि रामश्येते
रामः चिनोति इत्यत्रापि रामश्चिनोति इति रूपं सिद्ध्यति। सच्चित् अत्र पश्यतु इदानीं सकारं विहाय इदानीम् अन्यदुच्यते। यतः सूत्रे किमुक्तं स्तोः स्तोः इत्यस्य अर्थः कः? सच तच स्तौ तयोः स्तोः इति विग्रहवाक्यं। सच तच स्तौ। पद्मावती कथं? सा रामः ता रामः च सकारः ता रामः तकारः च किं किं कथं? साकार तकार षष्ठी द्विवचनं स्तोः। नैव करेक्ट षष्ठी द्विवचनं। यस् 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 सवर्गः नैव इदानीं अन्न वदतु कथं वर्तते? तवर्गः तथा दधन नैव तकार। विग्रहवाक्यं कथं? विग्रहवाक्यं कथं? स च तु च ज्ञातं वा? तदेव वदति। पद्मावती अपि समीचीनं न उक्तवती, भवती अपि। सकारः तकारः इति न तत्र। यदि सश्च तश्च सतौ इति भवति, तयोः सतोः इति भवति। अत्र तथा न। सिच तिच स्तौ तयोः स्तोः। अकार प्लश्लेषः मास्तु। अकारस्य योजनं न भवेत्। केवलम् अकारं विहाय सिच तिच स्तौ रामश्च कृष्णश्च रामकृष्णौ तयोः रामकृष्णयोः। तद्वदेव सिच तिच स्तौ तयोः स्तोः इति रूपम्। स्तोः इत्यस्य अर्थः कः? स इति सकारस्य तकारस्य च इत्येव अर्थः सिद्ध्यते अस्माकम्। अतः सकार तवर्गयोः इति उक्तं। अत्र सत् चित् इत्यत्र किं भवति? सत् इत्यत्र पुनः तकारः वर्तते। चित् इत्यत्र परे चकारः चवर्गः वर्तते। अतः यदा तकारस्य चवर्गः परे भवति तदानीं पुनः तवर्गस्य चवर्गः एव आगच्छति। तकारस्य स्थानप्रयत्नाभ्यां सावर्ण्यं केन साकं वर्तते? चकारेण साकम्। अतः किं भवति? सत् चित् सच्चित् इति रूपं सिद्ध्यति। सत् चित् सच्चित्। शार्ङ्गिञ्जयः इति वर्तते। शार्ङ्गिं जयः इत्यत्र अत्र पुनः शार्ङ्गिन् जयः इत्यत्र चवर्गः एव वर्तते। अतः किं भवति? शार्ङ्गिञ्जयः इति रूपं सिद्ध्यति। सर्वं तत्र लिखितं पश्यन्तु। Есть примеры с другими какими-то буквами, кроме та и на? Тха. अन्यत् उदाहरणम् अत्र लिखितं। सत् प्लस् शास्त्रं सच्छास्त्रम्। किं भवति? सत् शास्त्रं। सत् इत्यत्र तकारः वर्तते, शास्त्रम् इत्यत्र शकारः वर्तते। केन किं भवति? तकारस्य पुनः चकारः आगच्छति। सच शास्त्रम् इति अभूत्। अनन्तरं पुनः षष्ठोटि इति अन्यत् सूत्रं वर्तते। शस्य छो वा स्यात् अटि इति इदानीम् अत्र न लिखितम्, उत्तरत्र भवति। एवञ्च पुनः चकारः आगच्छति। अतः सच्छास्त्रम् इति शकारस्य स्थाने
महाप्राणच्छकारः आगच्छति सच्छास्त्रम् इति रूपं सिद्ध्यति ज्ञातं वा आचार्य प्रश्नः अस्ति रामः रामस्यते इति उदाहरणे रामस्यते रूपं यत् प्राप्तम् एतत् प्रायः विकल्पेन अस्ति कदाचित् अहं दृष्टवान् जनाः लिखन्ति रामस्यते कदाचित् रामः श्यते किमपि कार्यं तत्र नास्ति प्रायः आधिक्येन मया दृष्टं यत् रामः श्यते इति एव तिष्ठति परन्तु कदाचित् केचन लिखन्ति रामः ज्ञातं वा त्रिविक्रमस्य प्रश्नः ज्ञातो वा अन्ना सः पृच्छति विकल्पेन न विकल्पेन वा भवति शकार सकार यतः बहुजनाः रामः शेते इत्येव लिखन्ति रामश्येते इति न लिखन्ति अतः किम् अनेन सूत्रेण यदुक्तं तद् विकल्परूपेण आगच्छति वा इति अस्य उत्तरं वदतु अन्ना पद्मावती प्रश्नः ज्ञातः किल उत्तरं किम् नैव इदानीं त्रिविक्रमः वदति ओ प्रायः अत्र विकल्पः स्यात् इति यदि विकल्पः स्यात् तर्हि सूत्रकारस्य न ज्ञातं वा भोः सः लिखति विकल्पेन इति एवं किल लिखितवान् वा नैव लिखितवान् अतः इदं नित्यम् अनन्तरं प्रश्नः कः एवं चेत् कुतः रामः शेते इति बहुजनाः लिखन्ति तथा वक्तव्यं ज्ञातं वा परन्तु ई सन्धिकार्यम् इति यदुच्यते एतत् सर्वं सन्धिकार्यम् इको एणचि इत्यादि सर्वमपि सन्धिकार्यं भवति वाक्ये सा अपेक्षां याचते इति वर्तते इदं सन्धिकार्यं नित्यम् इति न सन्धिः सर्वत्र करणीया इति नास्ति नियमः वाक्यप्रयोगे अस्माकम् इच्छा वर्तते चेत् सन्धिं कर्तुं शक्यते इच्छा न भवति चेत् सन्धिं न कुर्मः कुत्रापि न कुर्मः अतः इदानीं संस्कृतभारती मध्ये किं कुर्वन्ति कुत्रापि सन्धिमेव न कुर्वन्ति ते विरलरूपेणैव सर्वं लिखन्ति ते यद्यपि सन्धिः आवश्यकी परन्तु वाक्ये सा अपेक्षां याचते इति तत् किं वर्तते अतः किं कुर्वन्ति अत्र सन्धिकरणेन सुलभतया संस्कृतज्ञानं न भवति इति दृष्ट्या सर्वत्र सन्धिं न कुर्वन्ति ते सर्वमपि तथैव लिखन्ति इदानीं तथा वाक्यम् एकं वर्तते अतः कर्तुं शक्यते अस्माभिः तथा न लिख्यते सर्वत्र अपि अस्माभिः पुनः इदानीं सन्धिः क्रियते एव तैः न क्रियते कुत्रापि न क्रियते तैः सारल्यं भवेत् इति दृष्ट्या परन्तु किं भवति वाक्यप्रयोगे तथा कर्तुं शक्यते इदानीं पद्मावती वा त्रिविक्रमो वा पद्यं रचयति अस्मिन् प्रसंगे कथम् अस्मिन् प्रसंगे तथा न लेखनीयं किं करणीयं सन्धिं कृत्वा एव लेखनीयम् अबद्धं भवति अन्यथा तथा न भवेत् वाक्ये नित्या धातूपसर्गयोः अन्तिरेकपदे नित्यम् नित्या धातूपसर्गयोः किम् आरम्भे किं वर्तते समासे नित्यं सा वाक्ये सा अपेक्षाम् अपेक्षते इति वाक्ये सा तत्र अस्माकम् अपेक्षां
सा इच्छति इति वर्तते तत्र किं श्लोकः कः तः विस्मरामि। किमपि वर्तते आरम्भे किं वर्तते नित्या इति भवति नित्या नित्या धातूपसर्गयोः समासे इति उक्त्वा वाक्ये साव्यपेक्षां समासे न एकपदे समासे सन्धिरेकपदे नित्या श्लोकस्य आरम्भः सन्धिरेकपदे नित्या नित्या धातूपसर्गयोः समासे सा नित्या ज्ञेया वाक्ये सा अपेक्षां व्यपेक्षते इति किमपि वर्तते सन्धिरेकपदे नित्या नित्या धातूपसर्गयोः इति श्लोकः सन्धिः एकपदे सन्धिः नित्या यदि एकमेव पदं क्रियते तर्हि सन्धिः करणीयः एव इदानीं रामश्येते इति उच्यते ततु अत्र एकपदे पुनः सन्धिः अस्माभिः करणीया सन्धिरेकपदे नित्या नित्या धातूपसर्गयोः अहं पश्यति Давайте завтра найдем его. गूगल मध्ये सर्वं पश्यति एकपदे नित्या नित्य धातुपसर्गयोः अनित्यसूत्रनिर्देशे अन्यत्र च नित्यम् अल्ल सा अनित्यं ज्ञायते और सम्यक् पठतु भोः पुनः एकवारं पठतु एवं स्पष्टतया पठतु सन्धिरेकपदे नित्या नित्या धातूपसर्गयोः अनन्तरं किं वर्तते समासे सा तु नित्या स्यात् वाक्ये सा अपेक्षां वाक्ये अनित्या वाक्येपि समासः न करणीयः इति नास्ति कर्तुं शक्यते सन्धिं न करणीयम् इति नियमो नास्ति अपेक्षां व्यपेक्षते अपेक्षां याचते इति वर्तते यदि इच्छा भवति तर्हि कर्तुं शक्यते इच्छा न भवति चेत् न क्रियते तावदेव सन्धिरेकपदे नित्या नित्या धातूपसर्गयोः नित्या सा समासेतु नित्या Finish now because I need devotees already. Yes. Hare Namaha. Shri Krishna Namaha. Hare Namaha. धन्यवादः